गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं सदभुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ताय सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां स्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शङ्करं लोकशङ्करं तुमेव माता च पिता सुमेव बन्धुश्च सता सुमेव विद्या कविरं सुमेव सर्वं नवदेव ॐ श्री परमात्मने नमः। अथ पंचमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासः कर्मणां कृष्ण पुनर्योगं संससि यच्छ्रेयेतयोरेकम् तन्मे ब्रूहि सुनिश्चितं। श्रीभगवानुवाच सन्न्यासः कर्मयोगच्च निःश्रेयसकरावुभौ द्वयोस्तु कर्म सन्न्यासः कर्मयोगो विशिष्यते। नित्यसन्न्यासी यो न त्वेष्टि न काञ्जति न द्वन्द्वो हि महाबाहो सुखं द्वन्द्वात् प्रमुच्यते। साङ्ख्ययोगो पृथग्बालाः प्रमदन्ति न पण्डिताः एकमप्याश्रितः सम्यक् उभयो विन्दते फलं यच्छान्तिः प्राप्यते स्थानं दत्योगैरपि सम्यक्। योगं शान्तिं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः। योगयुक्तो मुनि ब्रह्म अचेनाधिगच्छति योगयुक्तो विचिदात्मा विचेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लभ्यते नैव किञ्चित् करोतीति युक्तो मन्येत तदन्ववित् पश्यन् शृण्वन् संगृह्णन् अच्छन् गच्छन् सुखन् श्वसन् प्रलपन्ति संगृह्णन् उन्मिषन् निविशन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्तलिमिधारयन् ब्रह्मण्यादाय कर्माणि सङ्गं यत्त्वा करोति यः नित्यमेधसपापेन पद्मभद्रैवाम्बसा कायेन मनसा बुद्ध्या केवलैन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं यत्त्वा वशुद्धये उत्तः कल्मफलं यत्त्वा शान्तिभानोदिमयसृति अयुक्तः कामकारेण फले शक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्तेषु गन्धसि नमद्वारे पुरे देति नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्त्यते रागस्ते गच्छसि पापं न सेवसि प्रभुः अज्ञानेनावृतं ज्ञानं देवमुक्तस्ति दत्तनः ज्ञानेन तु वरं ज्ञानं तेषामाशिषमान् मनः निर्गो
सन्ति समं ब्रह्म तस्मात् ब्रह्म हि ते स्थिताः अप्रहिष्येत् प्रियं प्राप्य नोऽपि चेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाजस्पश्येत् वसक्कात्मा विन्द्यत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमक्षिते एयि सम्पर्शया भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति दैवे सोढुं प्राप्स्यैर्मोक्षणात् कामक्रोधो भवन्त्येदम् अयुक्तः नरः योऽं सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति सरन्ते ब्रह्मनिर्वाणं ऋषयक्षीणकल्मषाः छिन्नद्वैरायतान्मानः सर्वभूतहिते रताः कामक्रोधो वियुक्तानां यजीरान्तरते रथा अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मना पश्यन् सुन्मा बहिर्बाह्यम् अच्युतैरातरे भ्रुवोः प्राणासामौ समौ कृत्वा राचारं चरचारिणौ यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणाः यतजलामरिक्रोधः दुष्करा उत्तरे वचः रारण्यतपसा सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां नाशानां चान्दुकर्षति ओम चरति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनं संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। धन्यवादः।